वेदस्य तत्त्वमखिलं विनिवेदयन्तं वेदार्थसारनिकरं प्रतिपादयन्तं वेदस्य तत्त्वमखिलं विनिवेदयन्तं वेदार्थसारनिकरं प्रतिपादयन्तं काचिस्त शङ्करमठं परिमार्जयन्तं काचिस्त शङ्करमठं परिमार्जयन्तं श्रीचन्द्रशेखर गुरुं प्रणमामि सन्तं श्रीचन्द्रशेखरमठं प्रणमामि सन्तं ऐक्यं विदातुमिह भारतमाश्रयन्तं मैत्री प्रचारमनसा परिकल्पयन्तं ऐक्यं विदातुमिह भारतमाश्रयन्तं मैत्री प्रचारमनसा परिकल्पयन्तं सत्कामकोटिमठमस्य विभूषयन्तं सत्कामकोटिमठमस्य विभूषयन्तं श्रीचन्द्रशेखरमठं प्रणमामि सन्तं श्रीचन्द्रशेखरमठं प्रणमामि सन्तं शततमे पितपश्चरन्तं देशस्य सर्वशुभसञ्चयमामनन्तं वर्षे दुनाशततमे पितपश्चरन्तं देशस्य सर्वशुभसञ्चयमामनन्तं सिद्धस्य योगयुतमासनमाप्तवन्तं सिद्धस्य योगयुतमासनमाप्तवन्तं श्रीचन्द्रशेखरमगं प्रणमामि सन्तं श्रीचन्द्रशेखरमगं प्रणमामि सन्तं भाषासु संस्कृतमता परवाक्यतत्त्वं वक्तुं च वेत्तुमनिशं परिपारयन्तं भाषासु संस्कृतमता परवाक्यतत्त्वं